श्री शनि स्तोत्रम्। यः पुरा राजभ्रष्टाय नलाय प्रददो किल स्वप्रे सौरिः स्वयं मन्त्रम् सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतं नमामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र। नमो प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यो एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्रेषवपि न जायते। गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्च कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। सौरी शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरे कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव क्रंकाली कलहप्रिया कलही कर्टकी चापि अजा महिषी तुरंगमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राजभ्रष्टाय नलाय प्रददो किल स्वप्रे सौरिः स्वयं मन्त्रम् सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतं नमामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र। नमो प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यो एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्रेषवपि न जायते। गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्च कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। सौरी शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरे कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव क्रंकाली कलहप्रिया कलही कर्टकी चापि अजा महिषी तुरंगमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राजभ्रष्टाय नलाय प्रददो किल स्वप्रे सौरिः स्वयं मन्त्रम् सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतं नमामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र। नमो प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यो एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्रेषवपि न जायते। गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्च कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। सौरी शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरे कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव
क्रंकाली कलह प्रिया कलही कर्तकी चापि अजा महिषी तुरंगमा नामानि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते यः पुरा राजभ्रष्टाय नलाय प्रददो किल स्वप्रे सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र नमो प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यो एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्रेषवपि न जायते गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्च कृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरी शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरे कृता पीडा न भवति कदाचन ध्वजनी धामनी चैव क्रंकाली कलह प्रिया कलही कर्तकी चापि अजा महिषी तुरंगमा नामानि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते यः पुरा राजभ्रष्टाय नलाय प्रददो किल स्वप्रे सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र नमो प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यो एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्रेषवपि न जायते गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्च कृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरी शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरे कृता पीडा न भवति कदाचन ध्वजनी धामनी चैव क्रंकाली कलह प्रिया कलही कर्तकी चापि अजा महिषी तुरंगमा नामानि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते यः पुरा राजभ्रष्टाय नलाय प्रददो किल स्वप्रे सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र नमो प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यो एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्रेषवपि न जायते गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्च कृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरी शनैश्चरो मन्दः
पिप्पलादेन संयुतः। एतानि शनि नामानि प्रातरुत्थाय यः पठेत् तस्य शौरे कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव क्रंकाली कलह प्रिया कलही कर्टकी चापि अजा महिषी तुरंगमा। नामानि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राजभ्रष्टाय नलाय प्रददो किल स्वप्रे सौरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र। नमो प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यो एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्रेषवपि न जायते। गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्च कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरी शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनि नामानि प्रातरुत्थाय यः पठेत् तस्य शौरे कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव क्रंकाली कलह प्रिया कलही कर्टकी चापि अजा महिषी तुरंगमा। नामानि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राजभ्रष्टाय नलाय प्रददो किल स्वप्रे सौरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र। नमो प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यो एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्रेषवपि न जायते। गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्च कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरी शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनि नामानि प्रातरुत्थाय यः पठेत् तस्य शौरे कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव क्रंकाली कलह प्रिया कलही कर्टकी चापि अजा महिषी तुरंगमा। नामानि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राजभ्रष्टाय नलाय प्रददो किल स्वप्रे सौरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र। नमो प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यो एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्रेषवपि न जायते। गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः
शनैश्च कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरी शनिश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनि नामानि प्रातरुत्थाय यः पठेत् तस्य शौरे कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव क्रंकाली कलह प्रिया कलही कर्टकी चापि अजा महिषी तुरंगमा। नामानि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राजभ्रष्टाय नलाय प्रददो किल स्वप्रे सौरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र। नमो प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यो एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्रेषवपि न जायते। गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्च कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरी शनिश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनि नामानि प्रातरुत्थाय यः पठेत् तस्य शौरे कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव क्रंकाली कलह प्रिया कलही कर्टकी चापि अजा महिषी तुरंगमा। नामानि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राजभ्रष्टाय नलाय प्रददो किल स्वप्रे सौरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुस्त्वे फलप्रदो मे भव सूर्यपुत्र। नमो प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यो एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्रेषवपि न जायते। गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्च कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरी शनिश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनि नामानि प्रातरुत्थाय यः पठेत् तस्य शौरे कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव क्रंकाली कलह प्रिया कलही कर्टकी चापि अजा महिषी तुरंगमा। नामानि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। इति श्री शनि भार्या स्तोत्रम् सम्पूर्णम्।